श्रीशिवमहापुराणे तृतीयायां शतरुद्रसहितायाम् अथ सप्तविंशो अध्यायः। नन्दीश्वर उवाच शृणुतात प्रवक्ष्यामि शिवस्य परमात्मनः द्विजेश्वरावतारं सशिवं सुखदं सतां यः पूर्वं वर्णिसात भद्रायुर्नृपसत्तमा यास्मिन् ऋषभरूपेणानुग्रहं कृतवान् शिवः अध्वमस्य परीक्षार्थं पुनराविर्बभूवसः द्विजेश्वरस्वरूपेण तदेव कथयाम्यहं वृषभस्य प्रभावेण शत्रुजित्वा रणे प्रभुः प्राप्तसिंहासनस्तात् भद्रायुः सम्बभूवः चन्द्रागदस्य तनया सीमन्ति तन्नया शुभाङ्गजा पत्नी तस्याभवद्ब्रह्मन् सुसाध्वी कीर्तिमालिनी स भद्रायुः कदाचित् स्वप्रियया गहनं वनं प्रविशत्संविहारार्थं वसन्तसमये मुने अथ तस्मिन् वने रम्ये विजहार स भूपतिः शरणागतपालिन्या तया स्वप्रियया सह अथ तद्वर्मदृढतां प्रतीक्षण परमेश्वरः लीलां चकार तत्रैव शिवया सह शङ्करः शिवश्च भूत्वोभौ तद्विने द्विजदम्पती व्याघ्रं मायामयं कृत्वा विभूतौ निजलीलया अथा विदूरे तस्यैव द्रवन्तौ भव्यविह्वलौ अनवीयमानौ व्याघ्रेण रुदन्तौ तौ बभूवतुः अथ वृद्धौ च तौ तात भद्रायुः स महीपतिः ददर्श क्रन्दमानो हि शरण्यः क्षत्रियार्षभः अथ तौ मुनिशार्दूल स्वमाया द्विजदम्पती भद्रायुषं महाराज मुचुतुर्भयविह्वलौ द्विजदम्पत्युचुतुः पाहि पाहि महाराज नावुभौ धर्मवेत्तमा एष आयाति शार्दूलो जग्धूर्मावां महाप्रभो एष हिंस्रकालसमः सर्वप्राणिभयङ्करः यावन खादति प्राप्य तावनो रक्षधर्मवेत् नन्दीश्वर उवाच एतत्माकन्द्रितं श्रुत्वा तयोश्च नृपतीश्वरः अतिशीघ्रं महावीरः सायावध्वनुराददे तावदभ्ययत्य शार्दूलः सत्वरमाणो अतिमायिकः सा तस्य द्विजवर्यस्य मध्यजग्राह तां वधूं हे नाथ हे कान्त हा शम्भो हा जगद्गुरो इति रोरूयमानं तां व्याघ्रो जग्रास भीषणः तावत् स राजनिशीतेर्भलैर्व्यार्धमताडयत् नासा तैर्व्यथे किञ्चित् गिरीन्द्र इव वृष्टिभिः
सा शार्दूलो महात्सत्त्वो राज्ञः स्वैरकृतव्यथः बालादाकृष्यतां नारीमपाक्रमत सत्वरः व्याघ्रेणापहृतां नारीं विश्वविप्रो हविसीमितः लोके किं गतिमाश्रित्य रुरोदाति मुहुर्मुहुः रुदित्वा चिरकालं च सा विप्रो माययेश्वरः भद्रायुषं महीपालं प्रोवाच मद्दहारकः द्विजेश्वरुवाच राजङ्क ते महास्राणि का ते त्राणं महदनुः का ते 12,000 महानागायुतं बलम् किं ते खड्गेन शङ्खेन किं ते मन्त्रास्त्रविद्यया किं सत्त्वेन महास्त्राणां किं प्रभावेण भूयसा तत्सर्वं विफलं जातं याचान्यत्वयि तिष्ठति यस्य त्वं वनौकसां धातं नानिवारयितुं क्षमः क्षत्रस्यामं परो धर्मो क्षत्ता च परिरक्षणं तास्मिन् कुले चिते धर्मे नष्टे त्वजीवितेन किम् आर्तानां शरणाप्तानां त्राणं कुर्वन्ति पार्थिवः प्राणैरथैश्च धर्मज्ञस्तद्विना च मृतोपमः आर्तत्राणविहीनानां जीवितानां मरणं वरं धनिनां दानहीनानां गृहस्थाधिकृता वरं विशासनं प्राज्ञैर्वरमग्निप्रवेशनं कृपणानां नाथानां दीनानां परक्षणात् नन्दीश्वर उवाच इति तं विलपितम् तस्य स्ववीर्यस्य च ग्रहणं निशम्य नृपतिः लोकादात्मन्येवं चिन्तयत् अहो मे पौरुषं नष्टमद्य दैवी विपर्ययात् अद्य कीर्तिश्च मे नाष्टा पातकं प्राप्तमुत्कटं धर्मः कुलोचितो नष्टो मन्दभाग्यस्य दुर्मतेः नूनं मे सम्पदो राज्यमायुष्यं क्षयमेष्यति अद्य चैनं द्विजन्मानं हतदारं शुचार्दितं मृतशोकं करिष्यामि दत्त्वा प्राणानतीपि प्रियान् इति निश्चिन्त्य मनसा सा भद्रायुनृपोत्तमः पतित्वा पादयोस्तस्य बभाषे परिसान्त्वयन् भद्रायुर्वाच कृपां कृत्वा मयि ब्रह्मन् छत्रबन्धौ हतोजसि शोकं त्यज्य महाप्राज्ञ दास्याम्यद्य तु वाञ्छितम् इदं राज्यमियं राज्ञी ममेदञ्च कलेवरं तवद्धीनमिदं सर्वे किं ते अभिलक्षितं वरं ब्राह्मणवाच किमादर्शेन चान्धस्य किं गृहे भक्ष्यजीविनः किं पुस्तकेन मूढस्य निःश्रेकस्य धनेन किम् अतोऽहं हतपत्नी को भुक्तभोगिना कहिर्चित् इमां त्वाग्रमहिषि
कामये दीयतामिति भद्रायुर्वाच दातारसान्तवित्सस्य राज्यस्य गजवाजिनाम् आत्मदेहस्य कस्यापि कलत्रस्य च कैर्चित् परदारोपभोगेन यत्पापं समुपार्जितं न तत्क्षालयितुं शक्यं प्रायश्चित्तशतेरपि। ब्राह्मणोवाच आस्तां ब्रह्मवधं घोरमपि मद्यनिषेवणं तपसा विधमिष्यामि किं पुनः पारदारिकं तस्मात् प्रयच्छ भार्यां स्वामिमां कामना मे अपरः आरक्षणादयातानं गन्तासि निरयं ध्रुवं। नन्दीश्वरुवाच इति विप्रगिराभीतान् चिन्तयामास पार्थिवः आरक्षणान् महापापं पत्नीदानं ततो वरम् अतः पत्नीं द्विजाग्र्याय तत्त्वा निर्मुक्त किलीविषः सद्यो विहं प्रवक्ष्यामि कीर्तिश्च विदिता भवेत् इति निश्चिन्त्य मनसा समुजावाल्य हुताशनं तमाहूय द्विजं चक्रे पत्नीदानं सहोदकं स्वयं स्नातः शुचिर्भूत्वा प्रणम्य विबुधेश्वरान् तमग्निं त्रिः द्विजेश्वरः तमीश्वरं पञ्चमुखं त्रिनेत्रं पिनाकिनं चन्द्रकलावतंसं प्रलम्बपिङ्गान् शुजटाकलापं मध्यहसदास्करकोटितेजसं मृणालगौरं गजचर्मवाससं गङ्गातराङ्गोक्षितमौलिदेशकं नागेन्द्रहारावलिकण्ठभूषणं किरीटकन्याङ्गदङ्कणोज्ज्वलं शूलासिखाड्वाङ्गकुठारचर्म मृगाभयाष्टाङ्गपिनाकहस्तम् वृषोपरिस्थं शितिकण्ठभूषणं प्रोद्भूतमग्रे स नृपो ददर्श ततोऽम्बरात् द्रुतं पेतुदिव्याः कुसुमवृष्टया प्रणेर्दुर्देववाद्यानि देव्यश्च नुनुतुर्जुगुः तत्र जग्मुः स्तूयमाना हरिब्रह्मा तथासुरः इन्द्रादयो नारदाद्या मुनयश्चापरे अपि च तदोत्सवे महानासीत् तत्र भक्तिप्रवर्धनम् सती पश्यति भूपाले भक्तिनृमीकृताञ्जलौ ददर्शनानन्दविजृम्भिताशयः प्रवृद्ध बाष्पाम्बुविलिप्तगात्रः प्रहृष्टरोमसाहि गदाक्षरस्तुष्टाव गिर्भिर्मुकुलीकृताञ्जलिः ततः सा भगवान् राज्ञा संस्तुतः परमेश्वरः प्रसन्नः सः पार्वत्या तमुवाच दयानिधिः राजन्स्ते परितुष्टोऽहं भक्तया त्वधर्मतोऽधिकं वरं ब्रूहि सपत्नीकं
प्रयच्छामि न संशयः। भवभावपरीक्षार्थं द्विजो भूत्वा मागतः व्याघ्रेण सपरिग्रस्ता साक्षात् देवी शिवा हि सा व्याघ्रो मायामयो यस्ते शरीरक्षात् विग्रह धीरतां दृष्टुकामस्ते पत्नीं याचितवानहम् इत्याकर्ण प्रभोर्वाक्यं सा भद्रायुर्महीपतिः पुनः प्रणम्य संस्तूय स्वामिनं नतकोऽब्रवीत् भद्रायुर्वाच एक एव वरो नाथ यद्वान् परमेश्वर भवतापप्रतप्तस्य मम प्रत्यक्षतां गतः यददासि पुनर्नाथ वरं स्वकृपया प्रभो वृणेऽहं परमं व्यक्तो वरं हि वरदर्शभात् वज्रबाहु पिता मे हि सपत्नीको महेश्वर सपत्नीकस्तवहं नाथ सदा त्वत्पादसेवकः वैश्यः पद्माकरो नाम तत्पुत्रः सन्न्याभिदः सर्वानेतामहिषान् सदा त्वं पार्श्वगान् कुरु नन्दीश्वरुवाच अथ राज्ञे च तत्पत्नी प्रमत्ता कीर्तिमालिनी भक्तया प्रसाद्य गिरिशं ययाचे वरमुत्तमम् राज्ञुवाच चन्द्रागदो मम पिता माता सीमन्तिनी च मे तयोर्याचे महादेव त्वत्पार्श्वे सन्निधिं मुदा नन्दीश्वरुवाच एवमस्तवती गौरीशं प्रसन्नो भक्तवत्सलः तयोः कामवरं दत्त्वा क्षणादन्तर्हितोऽभवत् भद्रायुरपि सुप्रीत्या प्रसादं प्राप्य शूलिनः सहितः कीर्तिमालिनया बुभुजे विषयान् बहून् कृत्वा वर्षायुतं राज्यमव्याहतपराक्रमः राज्यं निक्षिप्य तनये जगाम शिवसन्निधिं चन्द्रागदोऽपि राजेन्द्रो राज्ञ सीमन्तिनी च सा भक्तया सम्पूज्य गिरिशं जग्मुतुः शाम्भवं पदं द्विजेश्वरावतारस्ते वर्णितः परमो मया महेश्वरस्य भद्रायु परमानन्ददः प्रभो इदं चरित्रं परमं पवित्रं शिवावतारस्य पवित्रकीर्तिः द्विजेष्वसंज्ञस्य माद्भुतं हि शृण्वन् पठन् शम्भुप्रदं प्रयाति या इदं शृणुया नित्यं श्रावयेद्वा समाहितः नार्चोतति स्वधर्मत्स परत्र लभते गतिं नाचोतति स्वधर्मत्स नाश्रोतते स्वधर्मात्स परत्र लभते गतिम् इति श्रीशिवमहापुराणे तृतीयायां शतरुद्रसंहितायां
द्विजेशाख्य शिव अवतार वर्णम नाम सप्तविंशो अध्यायः। ॐ नमः शिवाय शिवजी सदा सहाय। ॐ नमः शिवाय शिवजी सदा सहाय।